ऋचान्तः पोषमास्ते सा मन्त्रः वा न एतत् समाप्तं वीरयतेर्वा सीम् इति परिग्रहार्थीयो वा इत्यतः आरम्भः सीम् इति निपातः परिग्रहार्थीयः वा पदपूरणो वा परिग्रहः नाम सर्वतो भावः इत्यर्थः सर्वभावः सर्वतः इत्यर्थः विनिग्रहः नास्ति अत्र परिग्रहः कन्फ्यूषन् स्यात् कदाचित् अत्र परिग्रहः इत्यर्थः परिग्रहः सर्वतो भावः सर्वतो भावार्थे नीम् इति निपातः सः कदाचित् पदपूर्णोऽपि दृश्यते इति वदति पदपूर्णो वा इति उक्त्वा मन्त्रवाक्यमेकम् अत्र ददाति प्रसीमादित्यो असृजत् प्रसीमादित्यो असृजत् इति वाक्यम् अत्र उपसर्गः यत्र कुत्रचित् भवति वेदे तस्य क्रियापदेन साकं योगः अस्माभिः कल्पनीयः छन्दसि यत्र कुत्रचित् तिष्ठति यथा अत्र प्र इत्युपसर्गः आरम्भे असृजत् इति क्रियापदम् अन्ते तदा प्र प्लस् असृजत् इति अस्माभिः कल्पनीयं प्रासृजत् इति सृजति नाम कः अर्थः साधारण अर्थः अस्ति सृजति नाम लोके प्रसिद्धः अर्थः अस्ति निर्माणं करोति इति किन्तु तस्य मूलार्थः किञ्चित् विलक्षणः अस्ति बहिः प्रकाशनं विसर्जनं विसर्गः विसृजति नाम बहिः प्रकाशयति इत्यर्थः धात्वर्थः अस्ति सृज विसर्गे इति अतः सृष्टिशब्दस्यापि स एव अर्थः अव्यक्तात् व्यक्तयः सर्वाः प्रभवन्ति अहरागमे इत्युक्तमस्ति खलु तर्हि पूर्वं यत् अव्यक्ततया आसीत् तदेव व्यक्ततया पुनः दृश्यते अर्थात् बहिः निष्कासनकार्यमात्रं यदस्ति तत् सृष्टिशब्देन उच्यते तस्मात् नूतनस्य अर्थस्य कुत्रचित् निर्माणमिति जगति नास्ति स्थितस्य एव अन्यान्यरीत्या प्रकाशनमेव सृष्टिः अत्रापि आदित्यः सूर्यः सीम् प्रासृजत् आदित्यः सूर्यः सीम् सर्वतः रश्मीन् प्रासृजत् इत्यर्थः किरणान् प्रासृजत् प्रसृष्टवान् विसृष्टवान् सीम् इत्यस्य सर्वतः इत्यर्थः यतोहि सूर्यः यदा उदेति तदा सर्वत्र कान्तिः प्रसरति तत् टार्च लाइटवत् नास्ति तत् टार्च लाइट मध्ये तत्र परिमितदेशे एव प्रकाशः तिष्ठति किन्तु सूर्यस्य न तथा सर्वत्र प्रसरति तस्मात् सीम् इति परिग्रहार्थीयः निपातः इति वदति प्रासृजत् इति वा कुत्रचित् पाठे सीमादित्यो आदित्यः प्रासृजत् इत्येव प्रायः स्यात् तस्मात् प्रासृजत् इति वा इति प्रदर्शयति वस्तुतः प्रासृजत् इति अन्वयः कल्पनीयः इति वक्तव्यं स्यादपि प्रासृजत् बहिः प्रकाशितवान् कथम् इति चेत् सर्वतः इति वा सर्वतः इति च कल्पनीयम् अस्माभिः यतोहि सीम् इत्यव्ययम् अस्ति तस्य अर्थः सर्वतो भावः अन्यदुदाहरणं दर्शयति विसीमतस्सुरुचो वेन आवः इति तद् ब्रह्मसूक्तम् इत्यस्ति तस्य वाक्यमेतत् ब्रह्मसूक्तस्य आरम्भे
ब्रह्मजज्ञानं प्रथमं पुरस्तात् विसीमतः सुरुचो वेन आवह इति मन्त्रवाक्यम्। तत्र ब्रह्म नाम आदित्याख्यं ब्रह्म इति भाष्ये लिखितमस्ति। ब्रह्मजज्ञानं प्रथमं पुरस्तात् इति पूर्वदिशि जज्ञानं ब्रह्म जायमानम् आदित्याख्यं ब्रह्म इति उच्यते। सूर्यः ब्रह्म इत्यपि व्यवह्रियते, ब्रह्म सृष्टिकर्ता ब्रह्म इत्यपि सूर्यः व्यवह्रियते। अतएव तस्य पुराणे सुप्रसिद्धं नाम हिरण्यगर्भः इति। वेदेप्यस्ति हिरण्यगर्भः समवर्तताग्रे, सूर्यगोलकमेव तत्। अतएव सूर्यस्य सृष्टिकर्तृवाचकशब्दः अप्यस्ति सविता इति। सः सूते, तस्मात् सविता। विश्वरूपं हरिणं जातवेदसं परायणं ज्योतिरेकं तपन्तं सहस्ररश्मिः शतधा वर्तमानः प्राणः प्रजानाम् उदयत्येष सूर्यः। एतत् कुत्र अस्ति ज्ञायते वा? सूर्यस्य प्रसिद्धः मन्त्रः प्रश्नोपनिषदि अस्ति। सूर्य आत्मा जगतस्तस्थुषश्च इत्यप्यस्ति। उद्वयं तमसः परिपश्यन्तो ज्योतिरुत्तरमिति मन्त्रस्य अन्ते सूर्य आत्मा जगतस्तस्थुषश्च इति। तथा सूर्यः वर्णितः। भविष्यपुराणे सूर्यः एव ब्रह्म, सूर्य एव ब्रह्मा, सूर्य एव विष्णुः, सूर्य एव शिवः। एवं भिन्नभिन्नकल्पे भिन्नभिन्नरीत्या एव ब्रह्माण्डस्य व्यवस्था तिष्ठति। एवं सूर्यः आदित्याख्यं ब्रह्म, तदेव अत्र उच्यते विसीमतः सुरुचो वेन आवह। वेनः नाम मेधावी इत्यर्थः वेदे। वेनः मेधावी। कैश्चित् वा इनः इत्यपि पदच्छेदः कृतः अस्ति। इनः नाम सूर्यः इत्यर्थः अस्ति संस्कृते। किन्तु भाष्ये, सायणादिभाष्ये दुर्गाचार्यव्याख्याने वेनः नाम मेधावी इत्यर्थः लिखितः अस्ति। अर्थात् आदित्याख्यः अयं देवः वेनः, सः सीमतः सुरुचः व्यावः। वि इत्युपसर्गः पुनः आरम्भे अस्ति, आवह इति क्रियापदम् अन्ते। आवह नाम आवृणोत् इत्यर्थः। वि आवह व्यावह। व्यावह नाम व्यावृणोत्। व्यावह इति छान्दस शब्दः, छान्दसप्रयोगः व्यावह। व्यावृणोत् इति भाषायाम्। तर्हि सूर्यः किं कृतवान्? सीमतः सर्वतः सुरुचः रश्मीन् किरणान्। सुरुक् सुरुचौ सुरुचः सुरुचं सुरुचौ सुरुचः इत्येव शब्दः। किरणान् व्यावह। व्यावह नाम व्यावृणोत्। व्यावृणोत् नाम अन्तर्भावितण्यर्थः मन्तव्यः। व्यावारितवान्, आवरणं कारितवान् इत्यर्थः। आवरणं कृतवान्। सूर्यः तेजसा सर्वम् आवृत्य स्थितः इत्यर्थः। अन्तर्भावितण्यर्थः बहुत्र प्रयुज्यते। युष्माकं तत्र प्रसिद्धश्लोकः अस्ति खलु, नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारं। ननादढक्काम् इत्यत्र अन्तर्भावितण्यर्थः एव। आङ्ग्लभाषायाम् आधिक्येन तद्भवति। प्रायः प्ले प्ले इति शब्दः प्रयुज्यते, क्रीडति। तत्र प्ले इति अर्थः शुद्धधातुः अस्ति, किन्तु प्रयोगः अन्यथा क्रियते चेत् अन्तर्भावितण्यर्थः। कथं? ही प्लेस् तबला, तबलां वादयति इत्यर्थः।
प्ले इत्येव, प्लायय एवं किमपि नास्ति तत्र। तर्हि कश्चित् यथा हुसेन् बोल्ट् रन्स् वेरि फास्ट् इति भवति, ही रन्स् ए कम्पेनी, तदा किं जातं? न्यर्थः आगतः। रान् इति किमपि नास्ति, रून् रोन् एवं किमपि नास्ति तदा। एवम् अन्तर्भावितन्यर्थः तिष्ठति अत्र। ननादशब्दस्य कः अर्थः? ध्वनिं करोति। नदशब्दे नदन्ति, नद्यः, नदी शब्दस्य अर्थः स एव। प्रवाहकाले सौण्ड् करोति इति कारणात् नदति, नदी ध्वनिं करोति इत्यर्थः। किन्तु अत्र डक्कां नादयति इति स्यात्, किन्तु नादयामास इति तु न उक्तं, ननाद इत्युक्तं। नादयामास ढक्काम् इत्यर्थः। अत्र व्यावृणोत् सर्वतः, सीम् अतः इति पदच्छेदः कृतः। सीम् अतः इति पदच्छेदः कृतः। सुरुचः व्यावृणोत्, कः वेनः? अयं मेदे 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 मेदधावी सूर्यः। व्यावृणोत् सर्वतः आदित्यः, सर्वतः स्वकान्त्या सर्वं व्यावृणोत्, आवृतवान् इत्यर्थः। सुरुचः आदित्यरश्मयः सुरोचनात्, अत्र मन्त्रे स्थितः सुरुचशब्दः अयं सूर्यरश्मिवाचकः। दीपादीनां रश्मिवाचकः अयं नास्ति, अयम् आदित्यरश्मिवाचकः अत्र अस्ति। तस्मात् सुरुचः आदित्यरश्मयः। कस्मात् कारणात् तथा उक्तः ते तथाः इति चेत् सुरोचनात्, सम्यक् प्रकाशमानत्वादेव सुरुचः इत्युक्तः। रुचदीप्तौ इति अस्ति खलु धातुः, रुचदीप्तौ इत्यस्मात् सुरुक् इति शब्दः आगतः इति अस्य अभिप्रायः दृश्यते। सुरुक्, रुक्, रुचौ, रुचः। सुरोचनात्। ततः परं किं वदति? अपि वा इदानीम् अत्र सीमतः इत्यत्र किञ्चित् अन्यं पक्षं दर्शयति। प्रायः प्राचीनकालात् एवं स्यात्, तस्मात् भाष्यकारः तं पक्षमपि गृह्णाति। सः पक्षः अपि योग्यः इत्यर्थः, अन्यथा न गृह्णाति। सीम इत्येतत् अनर्थकम् उपबन्धम् आददीत पञ्चमीकर्माणम्। तत्र किञ्चित् अध्याहारं कृत्वा व्याख्यानं कर्तव्यमस्ति। वस्तुतः अत्र सीम् इति निपातः प्रकृतः अस्ति, किन्तु अत्र एवमपि एषः पदच्छेदं सीम, सीम, सीम् इति अर्धोच्चारः नास्ति, पूर्णोच्चारः। तदा किं भवति? वदति सीम इत्यत्र सीम् अस्त्येव, तत्र अनर्थकः उपबन्धः। उपबन्धः नाम पदपूरणार्थं वा वाक्यपूरणार्थं वा गृह्यमाणः वर्णः उपबन्धः इत्युच्यते। उपबन्धः प्रत्ययः इत्यर्थेऽप्युच्यते निरुक्तशास्त्रे। अत्र तथा अनर्थकम् उपबन्धम् आददीत
आददीत गृह्णीयात् तदा किं भवति सीमा इति भवति ततः परं पञ्चमीकर्माणम् उपबन्धम् आददीत इति पुनरन्वयः कल्पनीयः पञ्चम्यर्थकं प्रत्ययञ्च आददीत गृह्णीयात् पञ्चम्यर्थकः प्रत्ययः कः पञ्चम्याः तसिल् तर्हि पुनः अत्र तः एवं क्रियते चेत् किं भवति सीमतः इति सिद्ध्यति आरंभे अनर्थकः उपबन्धः अर्थं विना एव अ इति प्रत्ययः स्वीक्रियते तदनन्तरं पञ्चमीकर्माणम् उपबन्धम् आददीत शब्दमवलोकयामश्चेत् ज्ञायते अत्र पञ्चम्यर्थकः प्रत्ययः नाम तसिल् प्रत्ययः एव इति सीमतः इत्यस्ति तथैव व्याख्यानेषु प्रदर्शितमस्ति अस्य अर्थः कः स्यात् सीम्नः इत्यर्थः भवति तदा सर्वतः इति अर्थः नास्ति एवं ग्रहणे कृते सर्वतः इति अर्थः नास्ति सीम्नः सीमातः सीमतः सीमातः तो हि सीमन् शब्दः अस्ति खलु सीमन् इत्यस्य सीमतः इत्येव पञ्चम्या तसिलि कृते सीमन् शब्दः समासे नकारस्य लोपः पदान्तस्य पुनः तः सीमतः सीमन् शब्दः अप्यस्ति आकारान्त स्त्रीलिंग सीमा शब्दः अप्यस्ति तस्मात् तं शब्दमपि गृहीत्वा दर्शयति सीमातः इत्यर्थः तापि श्रोतृगणा किञ्चित् अधिक मन्दाः स्युः इति कारणात् प्रायः वदति मर्यादातः तर्हि एवं सीमतः कथा कुतश्चित् मर्यादातः सूर्यः सुरुचः व्यावः प्रसारितवान् इत्यर्थः इदानीं प्रसङ्गप्रसक्तं पदं दर्शयति सीमा सीमा इति एवं साधितवान् अयं तत्र सीमा इत्यस्य कः मर्यादा इत्यर्थः मर्यादा विशीव्यति देशौ इति तर्हि सीमा शब्दस्य कः अर्थः विशीव्यति देशौ विशीव्यति नाम विभजते सीव्यति नाम संयोजयति सीवनम् अस्ति खलु वस्त्रसीवनम् इत्युच्यते स्टिचिङ्ग् सीवनम् इदानीं विशीव्यति विरुद्धार्थः तदा विभजते तर्हि देशद्वयं विभजते तस्मात् सीमा एवं देशद्वयं सीमा इत्युच्यते तर्हि अत्र एकः इति देशद्वयमस्ति देशद्वयं विभज्य प्रदर्शयति सीमा विभागेन दर्शयति इति कारणात् सीमा विभजते विशीव्यति देशौ इति सीमा सीमा शब्दस्य एवम् अभिप्रायः अस्ति सम्यक् अस्ति विशीव्यति देशौ विभागेन दर्शयति एवं सीमिति प्रकरणं समापितवान् तत् इत्थमपि व्याख्या पद्धतिः अस्ति इति कारणात् पक्षान्तरं दर्शितवान् अस्ति त्व इति कश्चित् निपातः इदानीं निपात इति प्रसिद्धः किन्तु निपातः नास्ति त्व इति विनिग्रहार्थीयं सर्वनाम अनुदात्तम्
अर्धनाम इत्येके अर्धनाम इत्यप्यस्ति अस्य अर्धवाचकशब्देषु त्व इत्यपि गणितमस्ति तत्र निरुक्तशास्त्रे अग्रे अस्ति अर्ध इति हाफ् इत्यर्थकशब्दा ये स्युः तन्मध्ये त्व इत्यपि पठ्यते तस्मात् अर्धनाम इत्येके इति दर्शयति अर्थात् अर्धनाम इत्येके इति यदस्ति अयं पूर्वपक्षः नास्ति विकल्पः सः अर्धनाम नाम अर्धवाचकः अनुदात्तम् अस्ति एतत् निरुक्तशास्त्रे किमस्ति निपातः अन्ते अनुदात्तः इत्युच्यते अन्तानुदात्तः निपातः इति किन्तु अत्र त्व इति यदस्ति सः अनुदात्तः किन्तु निपातः नास्ति तदेव अस्य वैशिष्ट्यम् इति दर्शयति अर्धनाम इत्येके तर्हि इदानीम् आरम्भे सर्वनाम इत्युक्तवान् आसीत् त्व इति सर्वनाम अस्ति सर्वनाम्नः तालिकायां त्व इत्यपि पठ्यते खलु अस्माभिः सत्यं भाषायां त्व त्वत् इत्यादिकं पठ्यते अत्रापि तथा अस्ति ऋचां त्वः पोषमास्ते पुष्वान् गायत्रं त्वो गायति शक्वरीषु ब्रह्मा त्वो वदति जातविद्यां यज्ञस्य मात्रां विमिमीत उत्वः यज्ञक्रियायाः विनियोगं दर्शयति ऋत्विजः चत्वारः भवन्ति यज्ञे तेषाम् एकैकं कार्यं यदस्ति तत् कार्यम् इदानीं वर्णयति तत् यागारम्भे इत्थं दृश्यते इति कश्चित् वदति प्रायः ऋचां त्वः पोषमास्ते पुष्वान् त्वः नाम एकः कश्चित् एकः पुपुष्वान् पुपुष्वान् नाम पोषकः एकः पुपुष्वान् पोषकः ऋचां पोषमास्ते ऋङ्मन्त्राणां पोषं वृद्धिम् आस्ते करोति कुर्वन् आस्ते तिष्ठति इति वार्ता तर्हि एषः कः स्यात् ऋत्विक् चत्वारः ज्ञायन्ते खलु भवद्भिः चत्वारः ऋत्विजः होता उद्गाता अध्वर्यो ब्रह्मा तर्हि ऋङ्मन्त्राणाम् उच्चारयिता भवति होता तर्हि सः पुपुष्वान् पोषकः कथम् इति चेत् देवतायाः सान्निध्यं वृद्धिश्च स्तुत्या भवति यथा अस्माभिः मनसि एव ध्यानं क्रियते चेत् तत् वाग्रताय सम्पृक्तो वाग्रतप्रतिपत्तये इति स्तुतिकारणेनैव चित्ते देवतासान्निध्यम् उत्पन्नं वृद्धञ्च भवति इत्युच्यते तथैव अत्र ऋक् शब्दस्य अर्थः एव स्तुतिः इति अर्थः स्तुतिप्रधाना मन्त्राः सन्ति ऋग्वेदे तस्मात् देवता सान्निध्यं सम्पाद्य तत् वृद्ध्यर्थं ऋङ्मन्त्रोच्चारः क्रियते तद् वर्णयति ऋचां त्वः त्वः कश्चित् पुपुष्वान् एकः पोषकः ऋचां पोषमास्ते ऋङ्मन्त्राणां पोषणं वृद्धिं करोति अर्थात् यागस्य वृद्धिं सम्पादयति तेन प्रक्रियायाः वृद्धि त्वः शक्वरीषु गायत्रं गायति त्वः कश्चित् अन्यः ऋत्विक्
सः शक्वरीषु गायत्रं गायति। गायत्रं गायत्री छन्दोबद्धं मन्त्रं सः शक्वरीषु गायति। शक्वरी इति छन्दसः प्रकारः एव, तत्र अन्तर्भाव्य सः गायति। सामवेदे ऋङ्मन्त्राः एव आधिक्येन सन्ति। तस्मात् ऋग्वेदभागे स्थितान् मन्त्रान् सामवेदे यदा पाठयति तदा किञ्चित् परिवर्तनं कृत्वा सः गायति। तत्र यतोहि अत्र स्वरक्रमः भिन्नः। तद्दिशा कथयति गायत्रं त्वः गायति शक्वरीषु। गायति इत्यनेनैव अत्र ज्ञायते एतत् उद्गातुः कर्म अस्ति। एतत् अत्र उद्गीतम् उद्गानम् अस्ति इति दृश्यते। त्वः ब्रह्मा जातविद्यां वदति। त्वः कश्चित् ब्रह्मा, अन्यः अयं ऋत्विक् अस्ति, सः जातविद्यां वदति। सायणभाष्ये अस्ति जाते जाते विद्यां वदति। जाते जाते नाम प्रसंगे आगते आगते सति, प्रसंगे उत्पन्ने उत्पन्ने सति विद्यां ज्ञानम् उपदेशं बोधं वदति इत्यर्थः। ब्रह्मणः कार्यं किम् अस्ति? यागस्य साक्षित्वेन स्थित्वा यागप्रक्रियायां या काचित् त्रुटिर्जायते चेत्, किमपि त्यक्तं भवति चेत्, अधिकं यत्किञ्चित् भवति चेत् तत् मार्जयित्वा संशोध्यतेन एतत् एवं न एवमिति ज्ञापनीयं भवति। तदर्थमेव सः तिष्ठति। ब्रह्मा साक्षिभूतः यज्ञे। तस्मात् सः विद्यां वदति इति उच्यते। त्वः अपरः कश्चित् यज्ञस्य मात्रां विमिमीते। यज्ञस्य मात्रां निर्माति इति अर्थः। कश्चित् गणयति इत्यपि लिखितं। कः साधुः इति न ज्ञायते। यज्ञस्य मात्रां यज्ञस्य परिमाणं विमिमीते निष्पादयति अथवा गणयति। यज्ञस्य मात्रा नाम यज्ञस्य प्रक्रिया इत्येव अर्थः लिख्यते। तत्पक्षे किं भवति? यज्ञस्य मात्रां विमिमीते निर्मिमीते। विमिमीते इति शब्दः निरुक्तशास्त्रे एव वर्णितः अस्ति। अन्यत्र अग्रे तत्र निर्मिमीते इत्येव अर्थः। विमिमीते निर्मिमीते। कैश्चिदेवम् अत्र प्रश्नः क्रियते। वि इति पृथक् प्रदत्तमस्ति। वि मिमीते भाषायाम् एवं नास्ति। तत्र वि मिमीते इति। यतोहि भाषायां प्रादीनां पृथक् पदत्वं तथा न स्वीक्रियते। अस्ति वा? पदत्वं प्र इति पदमस्ति वा? पदं नास्ति। वेदे तत् पदमस्ति। अत एव विकृतिपाठेषु प्रादीनां पृथक् उच्चारः क्रियते खलु। तत्र विमिमीते इत्यस्ति। वि मिमीते मिमीते वि वि मिमीते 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 वि विमीते पृथक् उच्यते। एतत् पृथक् पदं। चत्वारि पदजातानि नामाख्याते चोपसर्ग निपाताश्च इति उक्तं। तस्मात् पृथक् लिख्यते। वि मिमीते। अध्वर्युः अयम्। अन्ते उक्तः त्वः इति शब्देन उक्तः अध्वर्युः ऋत्विक् इति मन्त्रस्य साधारणार्थः। मन्त्रस्य अर्थं यास्क एव सम्यक् विवृणोति। स्थूलार्थः अस्माभिर्दृष्टः इदानीम्। इति ऋत्विक् कर्मणां विनियोगमाचष्टे। ऋत्विजां यानि कर्माणि स्वीयानि सन्ति तेषां विनियोगम् अत्र आचष्टे वदति अस्मिन् मन्त्रे। ऋचाम् एकः पोषमास्ते पुपुष्वान् अर्थात् होता। एकः कश्चित् त्वः इत्यस्य अर्थः एकः इति अत्र प्रदर्शितम्।
त्वः एकः ऋचाम पोषमास्ते पुपुष्वान् होता। ऋङ् मंत्राणां पोषम वृद्धिं पुष्टिम आस्ते कुर्वन् तिष्ठति सः पुपुष्वान् इति अत्र मंत्रे वर्णितः, सः अत्र होता। ऋक् अर्चनी, ऋक् शब्दस्य का अर्थः अर्चनी, ऋचस्तुतौ इति धातुः अस्ति। ऋचस्तुतौ तस्य प्रायः ल्युट् प्रत्ययः। सत्यम्। अर्चनी, ऋक् अर्चनी, अर्चनी नाम का अर्थ स्तुतिः इत्यर्थः। ऋक् अर्चनी। गायत्रम् एको गायति शक्वरीषु उद्गाता। गायत्री छन्दोबद्धं मन्त्रं शक्वरीषु गायति। भवितुमर्हति एतत्। यतोहि गायत्री छन्दसि त्रयः पादाः सन्ति, शक्वरी छन्दसि 6 पादाः सम्भवन्ति। तदेव डबल् क्रियते चेत् 6 पादाः सम्भवन्ति। एतत् किम् अस्ति, चतुष्पदी अष्टपदी इति छन्दसि भेदः अस्ति। तदा कश्चित् किं करोति, प्राणायामं प्रत्याहारं नित्यानित्य विवेक विचारं जाप्य समेत समाधि विधानं कुर्ववधानं महदवधानं प्राणायामं प्रत्याहारं पुनरुच्चारयति, अथवा प्राणायामं प्रत्याहारं प्राणायामं प्रत्याहारम् इति उच्चार्यते, अष्टधा एव भवति। एवमेव पादत्रयात्मकं गायत्री छन्दः। शक्वर्यां 6 पादाः इति कारणात् तदेव डबल् क्रियते गायत्री एव चेत् 6 सम्भवन्ति। गायत्रं शक्वरीषु गायति इति वदति। तथा सामवेदे तत् किं भवति इत्यत्र मम तावत् ज्ञानमपि नास्ति। प्रायः तत् इत्थं भवति। शक्वरी नाम इत्थं, तत्र 6 चरणाः। भवतु। सः कः उद्गाता। सत्यम्। उद्गाता गानकर्ता, उद्गीतम् उच्चारयति उद्गाता। गायत्रं गायतेः स्तुतिकर्मणः। इदानीं गायत्री शब्द गायत्रम् इति पदम् आगतमस्ति प्रसंगतः, तस्य अर्थं किञ्चित् दर्शयति। गायते स्तुतिकर्मणः। प्रायः लोके गायन्तं त्रायते इति गायत्री इति उच्यते। गायन्तं जपन्तम् अथवा स्तुवन्तं जनं त्रायते इति गायत्री इति। तत् गायः शब्दस्य इन्द्रियमित्यर्थः। इन्द्रियाणि त्रायते इति गायत्री इत्यपि अस्य अर्थः अस्ति। भवतु यद्वा भवतु, गायत्रं गायतेः स्तुतिकर्मणः। संस्कृतं नाम भारतस्य संविधानवत् अस्ति। तत्र सर्वं कर्तुं त्यक्तुं च अवकाशः अस्ति। तत् चोरस्य ग्रहणं कथं कर्तव्यम् इत्यत्रापि नियमः अस्ति। सः कथं त्यक्तव्यः इत्यत्रापि तत्रैव नियमः अस्ति। तद्दिशा सः त्यज्यते। संस्कृते तथैव किमपि कृत्वा देवम् औणादिकरूपं वा किमपि एवम् आने एवम् इति दर्शयति। गायत्र स्तुतिकर्मणः गै शब्दे इति धातुतः वस्तुतः गायत्री शब्दः आगतः। शब्दः नाम सः केवलशब्दः नास्ति, स्तुत्यात्मकशब्दः इति द्रष्टव्यम्। स्तुतिकर्मणः स्तुत्यर्थकात् गै शब्दे इत्यस्मात् धातोः गायत्रम् इति पदं निष्पन्नम्। तस्मात् गायत्री मन्त्रः स्तुत्यात्मकमन्त्रः। शक्वर्यः ऋचः शक्नोते। शक्वर्यः अत्र काः वस्तुतः ऋचः एव, ऋङ्मन्त्राः एव ते। शक्नोते
यतोहि शक्नोतेः इति कारणम् उक्तवान्। शक्नोतेः अर्थात् शक्वरी इति यत् पदमस्ति तत् शकल् शक्तौ इत्यस्मात् आगतः शब्दः इत्यर्थः। शक्नोतेः शक्नोतेः अर्थात् शकल् शक्तौ इत्यस्मादेव इति कथं ज्ञायते? वदति तद्याभिर्वृत्रमशकद्धन्तुं तत्शक्वरीणां शक्वरीत्वम् इति विज्ञायते। इति विज्ञायते इति ह विज्ञायते इत्येवं प्रयोगः निरुक्तशास्त्रे मध्ये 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 लभ्यते। तत्र अर्थः एवं ब्राह्मणभागे ज्ञाप्यते इत्यर्थः। मन्त्रः ब्राह्मणमिति भागद्वयमस्ति खलु। मन्त्रब्राह्मणयोः वेदनामधेयम् इत्यपि अस्ति। तस्मात् मन्त्रे यः अर्थः अस्ति सः संक्षिप्तः अर्थः अस्ति। तस्य विस्तृतव्याख्यानं ब्राह्मणभागे लभ्यते। तस्मात् इति ह विज्ञायते इत्यादि इति प्रयोगे यत्र दृश्यते तदा अस्य अर्थः इत्थम् इति ब्राह्मणभागे ज्ञायते इति ज्ञापयन्नस्ति ग्रन्थकारः। अत्र अस्ति तद् याभिः वृत्रम् अशकत् हन्तुम्। इन्द्रः शक्वरीभिः वृत्रं हन्तुम् अशकत्। शक्वरीभिः ऋग्भिः वृत्रं हन्तुं वृत्रनामकं राक्षसं हन्तुम् अशकत् समर्थो जातः। तदेव शक्वरीणां शक्वरीत्वम्। एवमुच्यते एकेन वाक्येन सहस्रग्रन्थतः यत् वक्तव्यमासीत् तत् तेन उक्तं तदेव अस्य वक्तृत्वं। तथा सामर्थ्यमस्य तद्वत् एतदेव शक्वरीणां शक्वरीत्वम्। इन्द्रः तपस्यां कृतवान्, विष्णुं प्रार्थितवान्, धावितवान्, इतस्ततः गत्वा प्रार्थितवान्, किमपि न जातं। वृत्रं हन्तुं न पारयति। वृत्रस्तु प्रत्यहं पीडयन्नेव अस्ति। किन्तु यदा ऋचः शक्वरीषु सह पठितवान् तदा अस्य इत्थं सामर्थ्यम् आगतं यत् सामर्थ्येन सह वृत्रम् अहनत् अथवा किमुच्यते मारितवान्। वृत्रं हन्तुम् अशकत्। तर्हि शक्वर्यः शक्तिप्रदाः इत्यर्थः। एतत् स्वारस्येन आलोचयामश्चेत् शक्वरी इति शब्दः शकल् शक्तौ इत्यस्मादागतः इति सुवचम्। इति ब्राह्मणभागतः ज्ञायते। तद् याभिर्वृत्रम् अशकत् हन्तुं तत् शक्वरीणां शक्वरीत्वम् इति विज्ञायते। ततः परम् उत्तरार्धभागं वर्णयति। ब्रह्मा एकः जाते जाते विद्यां वदति। एकः ब्रह्मा जाते जाते विद्यां वदति। जाते जाते नाम कः अर्थः इति चेत् प्रसंगे निष्पन्ने सति उत्पन्ने सति अर्थात् त्रुटिः किंचित् किंचित् यत्र दृश्यते तत्र तादृशप्रसंगे वक्तव्यतायाः आवश्यकता यत्र तिष्ठति तदा जाते जाते विद्यां ज्ञानं वदति। तर्हि ब्रह्मा कः सः इति चेत् ब्रह्मा सर्वविद्यः। सर्वाः विद्याः वेदाः विद्याशब्दस्य यत्र साक्षादर्थः वेदः यस्य अस्ति सः सर्वविद्यः। एवम् अस्मद्गुरुभिः इत्थमुच्यते। सामान्यतया किम् अस्ति? ऋग्वेदज्ञः नाम होता, यजुर्वेदज्ञः अध्वर्युः, सामवेदज्ञः नाम उद्गाता, अथर्ववेदज्ञः नाम ब्रह्मा इत्यस्ति। किमर्थम् अत्र एवम् इति चेत् अथर्ववेदज्ञः नाम सः पूर्वम् एतत्त्रयं समापितवान् अस्ति इत्यर्थः। सर्वं जानाति स्म सः।
तस्मात् एतत्त्रयमेव ये पठितवन्तः ये च एतत् चतुष्टयं पठितवन्तः तेषां पृथक् पृथक् नाम श्रूयते अस्मिन् कालेऽपि। ते न पठितवन्तः इदानीं कैश्चिदुच्यन्ते केचिदुच्यन्ते चतुर्वेदी, केचित् त्रिवेदी त्रिपाठी इति उच्यते। ततः परं सर्वं नाममात्रेणैव त्रिपाठी त्रिपाठी इति पाठं तु न प्राप्तवान्। चतुर्वेदी एवं दीक्षित् इत्यादि शब्दाः वृथैव स्वीकृताः इदानीं। चतुर्वेदी सः एतत् अधीत्य एतदपि पठितवान् इत्यतः सर्वविद्यः इत्यर्थः। सर्वं जानाति सः, अर्थात् होतुः अध्वर्योः उद्गातुश्च यत् कार्यम् अस्ति तत् कार्यं सम्यक् जानाति। तस्मात् सः जाते जाते विद्यां वक्तुं समर्थः। ब्रह्मा सर्वविद्यः। ब्रह्मणः सम्मतिं स्वीकृत्य एव तत्र यत्किञ्चित् परिवर्तनम् आवश्यकं चेत् ब्रह्मणः सम्मतिं स्वीकृत्य एव उच्यते। ब्रह्मन्नपः प्रणेष्यामि। किञ्चित् उदाहरणं, जलम् एवं क्रियते चेत् ब्रह्मन् अपः प्रणेष्यामि, ब्रह्मन्नपः प्रणेष्यामि प्रक्रियायामस्ति यागे। ब्रह्मा नाम तत्र अध्यक्षः सः। ब्रह्मा नाम अत्र सृष्टिकर्ता ब्रह्मा नास्ति, तत् सादृश्येन अध्वर्युः तदेव इदानीं वर्णयति। ब्रह्मा सर्वविद्यः, सर्वं वेदितुम् अर्हति। पश्यन्तु, सर्वं वेदितुम् अर्हति सः, अर्थात् होतुः अध्वर्योः उद्गातुश्च कार्याणि ज्ञातुं समर्थः। ब्रह्मा नाम परिवृढः श्रुततः। अत्र यत् उक्तं तदेव वाक्यं शाङ्करभाष्येऽपि गृहीतमस्ति। ब्रह्मा देवानां प्रथमः सम्बुभुव इति मन्त्रस्य अर्थे व्याख्याने ब्रह्मा परिवृढः श्रुततः इत्येव लिखितं। निरुक्तवाक्यं तत्। ब्रह्मा परिवृढः महान्। परिवृढशब्दस्य अर्थः महान्। महान् नाम लोके प्रसिद्धमेकमस्ति कायमहत्त्वम् इति। कायमहत्त्वं। कायेन महान् भवति चेत् लोके गौरवं लभ्यते। एवं स्थूलं देहं गृहीत्वा एवम् आगच्छति चेत् आगच्छति तत्र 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 इति गौरवं प्रयच्छन्ति जनाः। कृशः भूत्वा वायुना एवं चाल्यमानः इव गच्छति, अयं कीदृशः भवति इति लोकः आलोचयति। काये महत्त्वम् अस्ति चेत् गौरवं किञ्चित् भिन्नम् अस्ति। छात्राः अपि किञ्चित् भीताः भवन्ति कायमाहात्म्येन। तेषां सम्यक् अस्ति, उचितमस्ति। परिवृढः ब्रह्मा परिवृढः कायेन न मन्तव्यं, श्रुततः ज्ञानात् सः महान्। सर्वं जानाति स्म। सृष्टिकर्ता ब्रह्मा यः सोऽपि तथा, अयमपि तथा। श्रुततः परिवृढः। ब्रह्म परिवृढं सर्वतः। ब्रह्म नाम वेदः अथवा शुद्धं ब्रह्म इति अर्थद्वयमपि व्याख्याने दृश्यते। ब्रह्मशब्दस्य श्रुति इत्यर्थेपि प्रयोगः अस्त्येव। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् इत्यादिषु ब्रह्म नाम वेदः इत्येव अर्थः। ब्रह्म वेदः यः अस्ति तद् ब्रह्म परिवृढं, तद् सुमहत्। सर्वमेव ज्ञानम् अत्र अस्ति इति कारणात् तत् महत्। सर्वतः तत् महत्। सवतः इति अत्र मुद्रणदोषः। सर्वतः एवं ब्रह्म अस्ति। अस्मिन् काले यागः क्रियते चेत् यः प्रक्रियां न जानाति, यागप्रक्रियां न जानाति, तत् सः ब्रह्मस्थाने तिष्ठति। भवान् ब्रह्मा भवतु इति उच्यते। यतोहि किमपि कर्तुं न जानाति, मन्त्रं वक्तुं न जानाति, तस्मात् भवान् ब्रह्मा। अस्मिन् काले इत्थमस्ति। अध्वर्युः सम्यक् अस्ति चेत् कार्यं चाल्यते एव।
यागस्य चालकः सः एव अस्ति। तस्मात् यः मोस्ट् एक्स्पर्ट् इत्यस्ति सः अध्वर्युर्भवति। यः किमपि न जानाति केवलं हेल्पर् भूत्वा तिष्ठति तम् आहूय भवान् आगच्छति ब्रह्मा भवति इति उच्यते। कदाचित् इत्थमपि कृतम् अस्ति, तत् प्रत्याम्नायः इत्यस्ति। प्रत्याम्नायः नाम तदभावे किञ्चित् व्यवस्था करणीया इति प्रत्याम्नायः। तदा तत्र नारिकेलफलं स्थाप्यते ब्रह्मणः स्थाने। नारिकेलफलं ब्रह्मणः स्थाने संस्थाप्य यागः चाल्यते। यथा रामस्य पादुकां संस्थाप्य भरतः राज्यं चालितवान् तद्वत्। किन्तु कुत्रचित् यागे तु ब्रह्मा सम्यगेव दृश्यते, किन्तु आधुनिककाले तादृशः ब्रह्मा विरलः। इदानीम् अध्वर्युः यज्ञस्य मात्रां विमिमीते एकः अध्वर्युः। यज्ञस्य मात्रां परिमाणम् अथवा कार्यं विमिमीते गणयति अथवा निर्माति एकः त्वः इत्यस्ति। त्वः अध्वर्युः। अध्वर्युः अध्वरयुः अध्वरं युनक्ति। अध्वर्यु शब्दस्य अर्थं दर्शयति। अध्वरं युनक्ति। अध्वर्युः नाम अध्वरयुः इत्यर्थः। अध्वरयुः नाम कः अर्थः? अध्वरं यः युनक्ति, अध्वरं यः योजयति, सः अध्वर्युः। अध्वर कार्यं सः चालयति इत्यर्थः। पुनः स्पष्टप्रतिपत्त्यर्थम् अध्वरस्य नेता इति लिखितवान्। नेता सः अग्रे अग्रे लीडर् भूत्वा चालयति। अध्वरस्य नेता अध्वरं कामयते इति वा। अयमर्थः कथमागतः इति कुत्रापि स्पष्टता नास्ति। अध्वरं कामयते इति कारणाद्वा अयम् अध्वर्युः। ओ न अस्ति, कारणं प्रदर्शयति। अपि वा अधीयानेयुः उपबन्धः न विनार्थः। युः इति प्रत्ययः अद्येत्र अर्थे युः इति प्रत्ययः। अद्येत्र अर्थकः युः इति प्रत्ययः। तदा किं भवति? अध्वर प्लस् युः, अध्वराणाम् अध्येता इत्यर्थः। तस्य अर्थः लिख्यते अध्वर्युवेदः नाम यजुर्वेदः अस्ति खलु। अध्वर्युवेदः इत्युच्यते। तो यागप्रक्रिया द्रष्टव्या चेत् प्रधानतया यजुर्वेदः। ऋग्वेदभाष्यभूमिकायाम् उच्यते ऋक् यजुः साम अथर्व इति क्रमे स्थितेपि। ऋग्भाष्यं द्वितीयतः कृतवान् सायणः, प्रथमं भाष्यं कृतवान् यजुर्वेदभाष्यम्। एवं क्रमस्य परिवर्तनं कुतः इति चेत् यागप्रक्रियायाः प्राधान्यदृष्ट्या यजुर्वेद एव प्रधान इति कृत्वा तस्य भाष्यं पूर्वम्। तस्मात् इमं भागम् अधीतवान् यः सः अध्वर्युः। अध्वरं यागप्रक्रियादिकम् अधीते, अधीयाने अध्ययनकर्तरि युः इति प्रत्ययः। अर्थात् अध्ययनकर्तृर्थकः युः प्रत्ययः अध्वरशब्दस्य। तदा अध्वरयुः इति आगच्छति। अध्वरयुः एव अध्वर्युः। अध्वर इति यज्ञनाम। केचित् पृष्ठतः स्थिताः एवं पृष्टवन्तः अध्वरयुः अध्वर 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 इति बहु कृतम्। अध्वर इत्येव किमिति न ज्ञातम्। अध्वर इति यज्ञनाम कदाचित् मुख्यमेव न भवति। जामाता कुत्रचित् भोजनार्थं गतवान्, न शूरगृहं गत्वा भोजनम् आरब्धवान्। पर्वकालः आसीत्। तत्र सर्वं
परिवेशे व्यषितमस्ति सब्जी इत्यादि सर्वं किन्तु तत्र मुख्यं खाद्यं यत् स्वीट् कृतमासीत् तत् अन्तं यावत् न दत्तं, तत्र स्थापितं दृश्यते। तदा किं कुर्मः? आलोचितवान् सः, कथाम् आरब्धवान्। एकमासात् पूर्वं मम परिचितः कश्चित् गच्छन् आसीत् मार्गे, तदा तत्र समीपे एव कश्चित् व्याघ्रः आगतः। अन्ये पृष्टवन्तः आश्चर्येण, समीपे वा? समीपे नाम वदामि अहम् इदानीं प्रायः तत् खाद्यपात्रं यावत् दूरे तावत् दूरे व्याघ्रः आगतः आसीत्। तदा सा शुश्रूः धावित्वा तत् त्यक्तं, सम्यक् त्वया स्मारितं, सम्यक् जातम् इति कृत्वा परिवेशितवती। प्रधानमेव त्यक्तं भवति कदाचित्। अध्वरः नाम कः? अध्वरः इति यज्ञनाम। ध्वरति हिंसाकर्मा तत्प्रतिषेधः। ध्वरति अर्थात् ध्वर हिंसायां धातुः, ध्वरति नाम हिंसां करोति इत्यर्थः। तत् प्रतिषेधः अत्र अस्ति इति, तस्य प्रतिषेधः यस्मिन् अस्ति सा तत् प्रतिषेधः, अर्थात् हिंसारहितः इति अस्य अर्थः। यागस्य हिंसारहितः इति शब्दस्य प्रसिद्धौ किं कारणम् इति तत्र कथयन्ति मीमांसकाः। केषुचित् श्रौतयागेषु प्राणिनः हत्या अस्ति, तदा देवतायागे हिंसा आवश्यकी वा इति केषाञ्चित् प्रश्नः। अर्थात् जन्तुं हत्वा देवताराधनम् इति किमेतत्? तदा तैः उत्तरम् एवं दीयते, तत् शास्त्रस्वारस्येन तैरुत्तरं प्रदत्तम्। अर्थात् वेदः यः अस्ति सः वर्णयति आरण्याः ग्राम्याश्च पशवः यागार्थम् उत्पन्नाः इति। पुरुषसूक्तभाष्यमधीतमस्ति वा भवद्भिः? आरण्या ग्राम्याश्च ये इति मन्त्रः आगच्छति खलु। यागार्थं सृष्टाः सन्ति पशवः, तस्मात् केषुचित् यज्ञेषु पशुहत्या अस्ति। अयं वेदः पण्डितानां ग्रन्थः नास्ति, अपौरुषेयः अयं वेदः, पण्डितैः स्वानुकूल्येन विरचितः ग्रन्थः नास्ति। तादृशे वेदे पशुहत्या विहिता अस्ति, तस्मात् क्रियते। तर्हि वेदः पशुहत्यां समर्थयति किम् इति चेत् न समर्थयति, किन्तु पशूनाम् उद्धारमपि करोति। अर्थात् यागे हतः पशुः उन्नतं जन्म प्राप्नोति इत्युच्यते। तत् कश्चित् अजः अस्ति चेत् सः अजत्वं, कुक्कुरत्वं, शृगालत्वं एवं भिन्नभिन्नजन्मानि प्राप्य अन्ते कदाचित् मानवजन्म प्राप्नुयात्। किन्तु सः यदि यागे हतः तर्हि डैरेक्ट्लि मानवजन्म प्राप्नोति। एवं तस्य उद्धारः अपि उच्यते। यागप्रयुक्तत्वादेव उद्धारः अस्य, अन्यस्मिन् प्रकरणे नास्ति। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यागे प्रयोक्तुं शक्यः अस्ति सः, लोकेऽपि तथा अस्माभिः। काल्याः पुरस्तात् प्राणिनः हत्या शक्यते, पर्वकारणेन सः प्राणी हतः। कदाचित् बान्धवाः समागताः इति कारणात् हत्या क्रियते चेत् न भवति इत्यर्थः। तदा अध्वरः नास्ति, तदा ध्वरः। किन्तु तत्र इतोपि कर्तुं न शक्यं। बान्धवाः समागताः, तदा काल्याः पुरस्तात् गत्वा काचक् इति क्रियते, आनीयते। एवमपि न भवति। तत् पर्वनिमित्तं तद् भवेत्, तदा प्रसादः। तदा पशुहत्या दोषः अस्य नास्ति, पशोः अपि उद्धारः अस्ति ईश्वरकार्ये विनियुक्तत्वात्। काले अपि ईश्वरः एव।
एवं सः दर्शयति। ध्वरति हिंसाकर्मा तत्प्रतिषेधः। एवं अध्वर्युः एव यागस्य चालकः, अध्वर्युः प्रधानः। अध्वर्युः सर्वं सम्यक् जानाति चेत् प्रायः कार्यं सर्वं सम्यक् एव सम्पद्यते। स एव यज्ञस्य मात्रां कार्यं निर्मिमीति, निर्माति, निष्पादयति। यागं कार्येन निष्पादयति अध्वर्युः। एतस्मादनन्तरम् एतत्, तस्मादनन्तरं तत्, एतत् सर्वं स एव गणयति। इन्द्राय पूर्वमाहुतिः दीयते, ततः परम् अग्नये आहुतिसङ्ख्या, एतत् सर्वं मनसि संस्थापयति अध्वर्युः। अत एव सः मिमीते गणयति। अस्तु।